पूजितः अन्वीयमानो राज्ञा च सानुयात्रेण धीमता एवम् विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिम् विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनाम् षट्समत्ययुः ततश्च 12 मासे चैत्रे नावमिके तिथौ नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु 5 ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह प्रोद्यमाने जगन्नाथम् सर्वलोकनमस्कृतम् कौसल्याजनयद्रामम् दिव्यलक्षणसंयुतम् विष्णोरर्धम् महाभागम् पुत्रमैक्ष्वाकुनन्दनम् लोहिताक्षम् महाबाहुम् रक्तोष्ठम् दुन्दुभिस्वनम् कौसल्या शुशुभे तेन पुत्रेणामित तेजसा